नमस्सर्वेभ्यः लघुसिद्धान्तकौमुद्याः अभ्यासवर्गे समेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। प्रथमः अभ्यासं कुर्मः। ये वक्तुम् इच्छन्ति हस्तमुन्नयन्तु, अहं नामम् आह्वयामि। भुवनेश्वरी शंकर महोदय। आं भगिनि। शीं धातुः तस्य लोपः शी इति शिष्यते। सम्यक्। नकारस्य हलन्त्यं नकारस्य लोपः हलन्त्यम् इति संज्ञात् लोपः एकनिमिषम्। धन्यवादः। धन्यवादः। नकारः हलन्त्यम् इति नकारस्य संज्ञा शी इति शिष्यते। अग्रिमं DN उमा भगिनी। उमा भगिनी एकनिमिषम्। श्रूयते वा भगिनी? आं श्रूयते। नमस्ते। सुप् प्रत्यय पकारस्य इत्संग सु इति शिष्यते। सम्यक्। पकारः संज्ञा पकारस्य इत्संज्ञा सु इति अवशिष्यते। अनुवर्तनीयम्। अग्रिमः। धन्यवादः महोदय। धन्यवादः। अग्रिमः अखिला सुरेश। नमस्ते भगिनी, सुप्रभातं। श्रूयते वा? नमस्ते। आं श्रूयते। अग्रिमपदमस्ति नुम् आगमः इति अस्ति। तत्र मकारस्य लोपः इत्संज्ञा प्राप्नोति। हलन्त्यम् इत्संज्ञाने तस्य लोपः इत्यनेन मकारस्य लोपः नु अवशिष्यते। सम्यक्। मकारः हलन्त्यम् इति मकारस्य संज्ञा नु इति अवशिष्यते। सम्यक्, धन्यवादः। अग्रिमम् गणपति स्वामी महोदय। नमस्ते भगिनी। डृकृङ् धातुः तत्र हलन्त्यम् इति जकारस्य इत्संज्ञा ञकारस्य इत्संज्ञा डृकृ अवशिष्यते। डुक्र इति धातुः ञकारस्य हलन्त्यम् इति संज्ञा डुक्र इति अवशिष्यते। सम्यक्। डृकृ इति अवशिष्यते। अग्रे करोमि वा? धन्यवादः महोदय। पद्माभरतन्। पद्माभरतन् महोदय। महोदय अन्म्यूट् कुर्वन्तु।
पद्मा भरतन् अन्म्यूट् कुर्वन्ति चेत् वक्तुं शक्नुवन्ति। पद्मा आर्। नमस्ते भगिनी। नमस्ते, वदन्तु। नमस्ते भगिनी। नमस्ते। श्रूयते श्रूयते। भू धातु, भू आदेशः। अत्र आदेशः तत्र हलन्त्यं नास्ति, भू एव। सत्यं, भू इत्येव अस्ति, अवशिष्यते। अत्र हलन् अन्त्यं हल् नास्ति। नास्ति। अग्रिमपि वदतु। प्रत्ययः अपि तत्र हलन्त्यं नास्ति। अन्त्यं हल् नास्ति, उक्त इत्येव तथैव भवति। सम्यक्, धन्यवादः। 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 अग्रिमम् शारदा जी। नमस्ते। नमस्ते। सप्तमः प्रश्नः। आट् आगमः इट् इट् इति हलन्त्यम् इत्संज्ञा अवशिष्यते। सम्यक्। तकारः इट् इति हलन्त्यम् इत्यनेन संज्ञा भवति, आकारः अवशिष्यते। धन्यवादः। धन्यवादः। अग्रिमः गायत्री लक्ष्मी नारायणन। गायत्री भगिनी। हरि ओम, गायत्री भगिनी वदतु भगिनी। हरि ओम। गीता एम चंद्रशेखर महोदय। हल् सूत्रं लकारस्य संज्ञा लोपः भवति, ह शिष्यते। ह शिष्यते। सम्यक्। लकारस्य इत्संज्ञा हलन्त्यम् इति संज्ञा हकारः शिष्यते। सम्यक्, धन्यवादः। वेंकटसुब्रह्मण्यन महोदय। जे वेंकटसुब्रह्मण्यन जगन्नाथ जी नमस्ते। नमस्ते। सन् प्रत्ययः नकारस्य इत्संज्ञा लोपः भवति, अन्ते अन्ते स अवशिष्यते। स अवशिष्यते। हलन्त्यम् इत्यनेन इत्संज्ञा, हलन्त्यम् इति सूत्रेण इत्संज्ञा भवति, सकारः अवशिष्यते। सम्यक्। सकारः अवशिष्यते। धन्यवादः। जिष्णु सुबेदी महोदय। नमस्करोमि। नमस्कारः। ज्ञा मध्ये तु हलन्त्यं नास्ति इत्यनेन कारणेन ज्ञा एव अवशिष्यते। ज्ञा इत्येव, तत्र अन्त्यम् अन्ते हल् नास्ति, ज्ञा इत्येव भवति। सम्यक्, धन्यवादः। अग्रे एषः अयम् अभ्यासः अस्ति।
कः प्रत्याहारः, के वर्णाः तत्र अन्तर्भवन्ति इति वक्तव्यम्। बालविघ्नेश जेवी, अन्म्यूट् कुर्वन्तु, भवतः सेल्फ् म्यूटेड् अस्ति, अन्म्यूट् कृत्वा वदन्तु। बालविघ्नेश जेवी। नमस्कारः। इको एनचि इत्यत्र ईवु ऋळ् इति चत्वारः वर्णाः सन्ति। प्रथमं कः प्रत्याहारः इति वदन्तु, अनन्तरं तत्र के वर्णाः इति वदन्तु। नाम उदाहरणार्थम् इको एनचि इति अस्ति, इक् इति प्रत्याहारः, तद् आदौ वदन्तु। प्रत्याहारः यन् इति प्रत्याहारः। पुनः अत्र इकः इत्यत्र ईवु इति चत्वारः। इक् इति प्रत्याहारे ईवु ऋ इति अन्तर्भवति। यतोहि इक् ईवुन् ऋलक्, अतः ईवु ऋ इति अन्तर्भवति। सम्यक्। अनन्तरं यण् इति अस्ति। यन् इत्यत्र यवरळ यवरळ इति हयवरट् लण्, इत्येवम्। आम् आम्, धन्यवादः। इतोपि अस्ति वा? खर् इति अत्र अस्मिन्नेव उदाहरणे इतोपि अस्ति वा प्रत्याहारः? अचि अचि इति अस्ति। अच् अचि इति सप्तम्याम् अस्ति। अत्र अयुणि दाद्य एवोङ् अयौच् इत्पर्यन्तम् सम्पूर्ण के वर्णाः सन्ति पृथक् वदामः। ऋळ् एवो ऐ औ अयौ। सम्यक्। अयुन् ऋलक् एवोङ् ऐ औच्। अस्ति इत्यनेन सर्वे स्वराः गृह्यन्ते। अ इ उ ऋ ल ए ओ ऐ औ। सम्यक्, धन्यवादः। धन्यवादः। गुरुमूर्ति रामस्वामी महोदय। खरीच इत्यत्र खर् खरीच इत्यत्र खर् प्रत्याहारः अस्ति। खर्, आम्। ख ख फ छ ठ थ च ट त क प श श स। सम्यक्। खर् इत्यनेन ख फ थ ठ त च ट त क प श श स। खप छटत कपै शशसर्, शशसर् पर्यन्तं वर्णाः भवन्ति। धन्यवादः। अग्रिमम्। Bhagini, can we ask one doubt? Yes, Bhagini, if I can. Yes. This khari cha purna sampurna sutram asti jhalam khari char samhitayam. So it gets 3 pratyahara. Jhal. No, just khar. Khari is separate. There are many sutras with khar. There is kharicha separate, prathak sutram asti kharicha. Okay. तत्र खर् मध्ये एते वर्णाः अन्तर्भवन्ति। Okay. Then in Iko Yanachi came, no? That is not seen in the sutra. न अवगम्यते, पुनः वदतु। Iko Yanachi, first question. Sampurna sutram asti ikah yarna achi samhitayam. तद् सूत्र अर्थः भवति। स्थाने यञ्च तद् सन्धि यदा पठामः तत्र आगच्छति। अत्र केवलं
सः प्रत्याहारस्य प्रत्यभिज्ञानं जस्ट टू रिकग्नाइज प्रत्याहार एंड तत्र के वर्णाः अन्तर्भवन्ति तदर्थं अभ्यासः यदा सः सन्दर्भः सन्धि पठनसन्दर्भे आगच्छति तदा पठामः। अस्तु भगिनि। सूत्रं तु इको एनर्जी इत्येव सूत्रम्। कंप्लीट सूत्र इज जस्ट इको एनर्जी। ओके। नमस्ते भगिनी। नमस्ते भगिनी। नमस्ते। एकः प्रश्नमस्ति। खरी च खर् प्रत्याहार अस्ति अन्ते इच् प्रत्याहार नास्ति वा? इच् वा? कुत्र खर् इत्युक्ते खरी च इति सूत्रम्। अस्मिन् सूत्रे कः प्रत्याहारः इति प्रश्नः। कः प्रत्याहारः के वर्णाः इति प्रश्नः। खर् इत्यनेन करहं जानामि। After khar, can't we have each khar, each a? So will it not come like that? न न खरीच इति सूत्रं तत्र actual pratyahara that is being used is only khar. Khari cha. You are asking about khari and cha, is it? Khar, each plus a. So I split into that pattern. That e and cha pritchati va bhavan mohdaya? Khar plus each plus a. So I split like that. So where is that? Where are you taking that from? Not able to understand. The kharicha is the sutram. In that sutram, we have khar is the kharicha is the sutram. The khar is the pratyahara part of the sutram that we are doing. The khar alone is the pratyahara. Kharicha is the complete sutram. The e and is not involved here. भगिनी खरीचा इत्यत्र खर् इच् इति छेदः भवति वा इति महोदयस्य प्रश्नः। तथा नास्ति। खरी इति एकं पदं च इति पृथक् पदम्। खर् इत्यस्य सप्तमी विभक्ति। खरी इति खर् शब्दस्य सप्तमी विभक्तिः। खरी इति एकं पदं च इति पृथक् पदम्। अतः तत्र इच् इति प्रत्याहारः नास्ति सूत्रे। ओके। संपूर्ण सूत्रे जल चर् नहीं अस्ति वा? अस्ति अस्ति संपूर्ण सूत्रे अस्ति किन्तु इदानीम् अत्र प्रश्नः सूत्रे यत् पदं दृश्यते तत्रैव पृष्टं तत्र अनुवृत्तिः अस्ति किन्तु इदानीम् अत्र सूत्रं दृष्ट्वा तत्र यः प्रत्याहारः तस्य एव अभ्यासः दत्तः। सम्पूर्णसूत्रे तु अस्ति झलां चर् भवति। चर्। धन्यवादः। शिवसुब्रह्मण्यन मीनाक्षी सुंदरम। धन्यवादः। श्रूयते वा भगिनी? आं श्रूयते। आम्। अग्रिमं सूत्रं हलो यमां यमि लोपः प्रत्याहारः। प्रथम प्रत्याहारः हल् सर्वाणि व्यञ्जनानि एव। द्वितीय प्रत्याहारः यम्। तत्र एकवारं वदन्ति वा के वर्णाः इति पृथक् एकवारं? ओके। ञ म ङ ण न ञ ज ब गडद जबगडद क प च ट च ट त क प स ष स ह इत्येव। धन्यवादः। धन्यवादः। द्वितीय प्रत्याहारः द्वितीय प्रत्याहारः यम् य व र ल ङ म ङ न न एतानि वर्णानि। सम्यक्। धन्यवादः महोदय। धन्यवादः। थैंक यू।
अग्रिमम् भावना लक्ष्मी वरागन भावना लक्ष्मी अन्म्यूट् कुर्वन्तु। भावना महोदय भवन्तः डिफाल्ट् सेल्फ् म्यूट् एकनिमिषम् अन्म्यूट् कृत्वा वदन्तु वक्तुं शक्नुवन्ति। श्रूयते वा? आं भावना महोदय। आम् नमस्ते भगिनी। नादिति इति सूत्रे इच् इति प्रत्याहारः अस्ति। तत्र इ ऋ ल ए ओ ऐ औ एते वर्णाः सन्ति। आम् इच् इति प्रत्याहारः इ उ ऋ ल ए ओ ऐ औ। सम्यक् धन्यवादः। धन्यवादः। अग्रिमम् साई श्रीमती अग्रिमम् नमो नमः। अत्र इग्यणः सम्प्रसारणम् इति इक् इति प्रत्याहारे इ उ ऋ इति वर्णाः यण् इति प्रत्याहारे य व र ल इति दृश्यन्ते। धन्यवादः। इत्यत्र इ उ ऋ यण् इत्यत्र य व र ल। धन्यवादः। अग्रिमः MP बालसुब्रह्मण्यन महोदय। नमस्कारः महोदय। नमस्कारः। जलं जषि अत्र त्रीणि अस्ति, त्रीणि सन्ति। त्रयः प्रत्याहारः। जल इत्यस्य प्रथम वर्ग द्वितीय वर्ग तृतीय वर्ग चतुर्थ तथा ऊष्म वर्णानि। सत्यं सम्यक्। एकवारं वर्णाः वदन्ति वा? झ भ घ ढ ध वर्णाः। झल् इत्यत्र झ भ घ ढ ध झ भ घ ढ ध ज ब घ ढ ध ख भ छ ठ थ च ट त ख प श श सह। सम्यक्। झल् यत्र भ प्रथम द्वितीय तृतीय चतुर्थ वर्णाः एवं च ऊष्माणः शशसः। जश् इति जबगणद जबगणद तृतीय वर्ग तृतीय अन्यः झष् वर्ग चतुर्थः वर्ग तृतीयः जबगणद जबगणद। सम्यक्। तृतीय चतुर्थ वर्णाः जभ घ ढ ध जब गणद। झल् इत्यनेन प्रथम द्वितीय तृतीय चतुर्थ वर्णाः ऊष्माणः च। जश् इत्यनेन वर्ग प्रत्येकवर्गस्य तृतीय वर्णाः जब गणद झष् झभ घ ध जब गणद तृतीय चतुर्थ वर्णाः। सम्यक् धन्यवादः। धन्यवादः।
मंजुला वासुदेवन महोदय, मंजुला वासुदेवन। नमस्ते भगिनी। नमस्ते। इणो यण् इति इण् हलन्ते प्रत्याहार इ उ सारी इ उ र ल ए ओ I O ह य व र ल इण् यण् य व र ल यण्। सत्यं, सम्यक्, धन्यवादः। अत्र एकः विषयः, इन् इत्यनेन सर्वदा परनकारेण सह एव भवति इन् प्रत्याहारः। कदापि अ-इवुण् इति अस्ति किल, तत्र इकार उकारस्य ग्रहणं न भवति। सर्वदा इण् इत्युक्ते इण् प्रत्याहारः इन् प्रत्याहारः सर्वदा परनकारः, हयवरड् लण् इति अस्ति किल, तत्र तेन नकारेण एव भवति सर्वदा। एषः स्मर्तव्यः। ओके। यण् इत्यत्र यवर्। अग्रिमः मोहन महोदय। नमस्कारः भगिनी। नमस्कारः। सूत्रस्य एच् प्रत्याहारः ए ओ ऐ औ इति वर्णाः। सत्यं, वृद्धिरेचि एच् ए ओ ऐ औ। सम्यक्, धन्यवादः भगिनी। मम एको प्रश्नः आसीत्। मैं अत्र चैट विंडो मध्ये प्रश्नं पृष्टवान्। हलो यमां यमि लोपः इत्यत्र हकारद्वयं गणनीयं वा एकवारम् अलम्? कुत्र महोदय? हकारस्य अत्र हकारद्वयम् अस्ति। हकारद्वयं गणनीयं वा एकवारमेव अलम् हकारस्य गणनम्? द्विवारग्रहणेन नाम तत्र हकारस्य ग्रहणं मृदुव्यञ्जनेन सह गणनार्थं तत्र भवति। अत्र ऊष्मवर्णे सह ग्रहणार्थं द्वितीयः हकारः तस्य प्रयोजनं भवति। परन्तु महोदय अत्र तु केवलं कति प्रत्याहाराः सन्ति? यदि यम् अत्र तु अस्मिन् सूत्रे तु यम् इति द्विवारं भवति, तत्तु न गणयामः वयं। केवलं हल् यम् इति प्रत्याहारद्वयम् अस्ति। हल् मध्ये तु एकवारं हकारस्य ग्रहणमेव, परन्तु सूत्रेषु द्विवारग्रहणार्थम् एकं प्रयोजनमस्ति। हल् इत्यत्र एकवारमेव, नाम वयं भगिनीम् अपि एकवारं स्पष्टीकुर्मः, पृच्छामः भगिनीमपि। अस्तु भगिनी, धन्यवादः। अग्रिमं मृत्युञ्जय जोशी महोदय। मृत्युञ्जय जोशी महोदय। अधुना श्रूयते मम ध्वनि महोदय? श्रूयते। हसि च इति सूत्रे हस् इति प्रत्याहारः अस्ति। हस् प्रत्याहारे अन्तर्भवन्तः वर्णाः सन्ति ह य व र ल यमाङ्गाणान झभ घड ध जब गड द। धन्यवादः। सम्यक्। ह य व र ल यमाङ्गाणान
झभघडध जबगडद तृतीय हस् इति तृतीय चतुर्थ एवं पंचम अन्तस्थाः हयवर यवरल पुनः हकारः। अग्रिमः मुग्धा कौलाव मुग्धा महोदय श्रूयते वा? आं श्रूयते। अभ्यासे चर्च इति सूत्रस्य चर् इति एकः प्रत्याहारः अस्ति। चट तक प श श स। सम्यक्। चर् इति प्रत्याहारः च ट त क प श श स। धन्यवादः। धन्यवादः। अत्र अस्ति अत्र नाम कः प्रत्याहारः इति वक्तव्यम्। मुरलीयन् महोदय मुरली महोदय अकारं विना अन्ये स्वराः नाम एकं डेफिनेशन् दत्तमस्ति तस्य कः प्रत्याहारः भवति इति वक्तव्यम्। मुरली महोदय यस मैम नमस्ते मैम। आं नमस्ते। इच् प्रत्याहारः इच् सत्यम् अकारं विना अन्ये स्वराः सामान्यतः अच् इति स्वराः भवन्ति अकारं विना इत्युक्ते इच् इति भवति। थैंक यू। अग्रिमं मैथिली रामस्वामी महोदय आम् मैथिली रामस्वामी हेलो श्रूयते वा? आं श्रूयते। अस्तु यकारं विना अन्यानि व्यञ्जनानि बल् प्रत्याहार। सत्यं बल् प्रत्याहार। यतोहि हयवर इति आरभते हकारः पुनः आगच्छति सो यकारं विना बल् इति प्रत्याहारः भवति। सत्यम्। अग्रिमः नीलं शर्मा नीलं महोदय नमस्ते। वर्गाणां प्रथमवर्गः उत्तरं चय। चै सम्यक् चै च ट त क प। धन्यवादः। DN उमा महोदय DN उमा महोदय अस्तु भगिनी श्रूयते वा? श्रूयते। अन्तस्थाः प्रत्याहारः यण् यवरल। धन्यवादः। सर्वेपि म्यूट् कुर्वन्तु। कलावती सुन्दरं कलावती महोदय कला अन्म्यूट् कृत्वा वदतु। मृदुव्यञ्जनानि हश् हश् प्रत्याहारः हश्। धन्यवादः।
अग्रिमः ललिता गणेशन् महोदय, ललिता महोदय। अन्तस्थाः अनुनासिकव्यञ्जनानि च, एतद् द्वयमपि मिलित्वा श्रूयते वा? आम् श्रूयते वा? आं श्रूयते। नमस्कारः भगिनि, नमस्कारः। अन्तस्थाः अनुनासिकव्यञ्जनानि, अन्तस्थाः यवरल यल् व्यञ्जनानि प्रश्नः अन्तस्थाः अनुनासिकव्यञ्जनानि द्वयमपि कस्मिन् प्रत्याहारे अन्तर्भवति? द्वयमपि अन्तर्भवितव्यं तादृशं मिलित्वा। अन्तस्थाः यम् सत्यम्। अन्तस्थाः यवरल यण् हैब्रिड् लन् भवति, पुनः यमङ्गणन द्वयमपि मिलित्वा यम् इति भवति। ओके, थैंक यू। अत्र प्रश्नः द्वयमपि मिलित्वा कः प्रत्याहारः भवति इत्येव प्रश्नः। अग्रिमः। धन्यवादः। धन्यवादः महोदय। पद्मनाभन अय्यर, पद्मनाभन महोदय। कर्कशव्यञ्जनानि। कर्कशव्यञ्जनानि कर्कशव्यञ्जनानि खप छठ थ खपै खप छठ थ खप शसस खप छठ छठतौ कपै शसस हल् शसस खर् इति भवति। खर् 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 प्रत्याहार। एतेव कर्कशव्यञ्जनानि। ख आरभ्य ख फ छ ठ थ षटत कपै कपै शशसर्। प्रथम द्वितीय प्रत्येकवर्गस्य प्रथम द्वितीयवर्णाः एवं च श श स एते कर्कशव्यञ्जनानि भवन्ति। धन्यवादः। श श स पर्यन्तम् अतः एव खर् शशसर् इत्यस्ति किल, अतः ख आरभ्य सकार। भगिनी, मम प्रश्नः अस्ति एकः। आम् वक्तुम् इच्छामि। अत्र मृदुव्यञ्जनानि इत्यस्य प्रश्नस्य कथं हश् इति आसीत् उत्तरं पूर्वस्मिन् पृष्ठे? तत्र एतस्मिन् विषये अग्रे विस्तारेण विस्तृतरूपेण पठ्यते। कथं नाम वर्णविभागः विस्तृतरीत्या भगिनी पाठयिष्यति। स्वराः, व्यञ्जनानि, मृदुव्यञ्जनं, कर्कशव्यञ्जनं तस्मिन् सन्दर्भे ज्ञायते। मम प्रश्नः तु तत्र हश् इति उत्तरं दत्तं, किमर्थमिति मृदुव्यञ्जनानि हश् इति दत्तं खलु, किमर्थं हश्? तदेव मृदुव्यञ्जनानि हयवर ल ञम गणन झ भ घढ ध झभ घढ ध जब गडदश। अस्तु, मृदुव्यञ्जनानां हयवरट् तृतीय चतुर्थ पञ्चम एवं च हयवरल एते वर्णाः मृदुव्यञ्जनानि इति कथ्यन्ते। हयवरल अपि? आमाम्। अस्तु अस्तु अस्तु, धन्यवादः। तृतीय चतुर्थ पञ्चम यवरल हकारः यवरल अन्तस्थाः पुनः हकारः एते सर्वेपि मृदुव्यञ्जनानि इति। कथम् एतस्य विषये इतोपि अस्तु अस्तु पाठयिष्यति। धन्यवादः।
अग्रे परिमला श्रीनिवासन महोदय। अन्म्यूट् कुर्वन्तु, अन्म्यूट्, सेल्फ् म्यूटेड् इति अस्ति। नमस्ते महोदय। नमस्ते। वर्गाणां तृतीय चतुर्थवर्णाः। तृतीयवर्ण जश् प्रत्याहारः तबगड। चतुर्थवर्णाः जब गड द। आहत्य मृत्यु वर्गाणां तृतीय चतुर्थवर्णाः। तृतीय चतुर्थवर्णानि। प्रत्याहारः कः भवति? प्रत्याहार ये तृतीय प्रत्याहार जश्। एतत् द्वयोः मिलित्वा झभै घडदश् जबगड। चतुर्थवर प्रत्याहार जबगड जद्। तत्र सूत्रे माहेश्वरसूत्रेषु पश्यामः चेत् झभै घडदश् इति चतुर्थवर्णाः भवन्ति। झभै घडदश् एवं तृतीयवर्णः चेत् जबगडदश् इति भवति। अतः झकारतः आरम्भं कुर्मः जबगडदश्। जबगडदश् जबगडदश्। चतुर्थवर्णानां झभै घडदश् अस्ति, पुनः तृतीयवर्णानां जबगडद। धन्यवादः महोदय। प्रज्ञा तेजस्वी। नमस्ते। है है इति प्रत्याहारः ऊष्मवर्णान् विहाय अन्यानि व्यञ्जनानि। है इति हयवरट् सूत्रस्य आरभ्य कपै इति सूत्रं पर्यन्तं वर्णाः। तत्र हकारः अपि ऊष्मवर्णः भवति। हकारः आदौ हकारः तदपि ऊष्मवर्णेषु एव अन्तर्भवति शशचः। अतः यै इति भवति। यतोहि हकारः आदौ हकारः अस्ति सोऽपि ऊष्मवर्णेषु एव अन्तर्भवति। यै इति भवति। हकार तत्र हकारः न भवति, पुनः अधः शशसर् हल् तदपि न भवति। अस्तु अग्रे प्रवीणा महोदय। आम्, वर्णानां प्रथम द्वितीय तृतीय चतुर्थ वर्णाः जय। चतुर्थ वर्ण जय इति भवति। झभै घडदश् जबगडदश् जबगडदश् छठथ चतुर्थव कपय झै इति भवति। अन्य कोऽपि प्रश्नः अस्ति वा? अभ्याससम्बद्धप्रश्नाः? जनानां शाशासः अपि अन्तर्भवन्तः खलु? सम्यक् न श्रुतं, पुनः एकवारं। कर्कशव्यञ्जनानाम् इत्युक्ते शाशासः अपि अन्तर्भवति। अस्तु, धन्यवादः। तदेव ऊष्मवर्णाः इत्युक्ते
यदा वर्णविभागः वर्णविषये भगिनी पाठयिष्यति तस्मिन् समये ज्ञायते। भगिनी तत्र एकवारं पृष्ठतः गच्छति वा? इणो एण् इत्यत्र किं दर्शितम्? She is explaining question answers session எங்களுக்கு ஹோம்வொர்க் கொடுத்திருக்க ஆளெல்ல ஆன்சர் பண்ண அந்த மற்றவள் வருவள் மெயின் வேல்யூ प्लीज म्यूट अदर्स। तत्र इण् इति धातुः, इणः इण् धातोः यण् भवति इत्यर्थः। अतः इण् इति तत्र प्रत्याहारः नास्ति। इण् इति प्रत्याहारः भवितुम् अर्हति। यत्र इण् इति प्रत्याहारः अस्ति तत्र णकारपर्यन्तं लणः णकारपर्यन्तं ग्रहणं भवति, किन्तु अत्र इणो एण् इत्यत्र इण् इति धातोः अचिपरे यण् आदेशः भवति इत्यर्थः। तत्र इण् इति धातुः इण् गतौ इति धातुः अस्ति, एतीतः यन्ति इति। यण् इति प्रत्याहारः। तदेकं चिन्ता नास्ति, तत्र कदाचित् अत एव अस्माभिः सूत्राणि सप्रसङ्गम् अध्येतव्यानि। चिन्ता नास्ति, एकं क्षणं केचन प्रश्नाः सन्ति। तत्र बहुभिः अत्र पृष्टमस्ति everybody is muted iti. Please note that in webinar everybody is muted by default, because as we just heard now, somebody is talking in the background. It causes a lot of problems, even though it seems as if it is inconvenient for people to be muted. It is required for the class, because otherwise there will be a lot of background noise. Please raise your hands. We will try to give a chance one by one as much as possible. Please understand that with nearly 200 people, it is also a difficult task for us to monitor everybody and then make sure that we are giving chance to as many people as possible. We are trying our best to do it. Bhagini is doing it, but in case sometimes it gets repeated, somebody gets a chance twice, please don't mind it. If somebody else doesn't get a chance, we will definitely try to give a chance to everybody as far as possible. So if you keep participating in the sessions every week, you will get a chance. Okay. So there are a couple of questions which I want to answer. Okay. How a few are unmuted and talk on their own? No, when Bhagini is giving a chance to answer, she would have unmuted, and later it is expected that they mute themselves. Otherwise, nobody can unmute themselves. Okay. Okay, so there are a couple of questions here. Varganam prathama varnaha, answer is chai, not clear. Chai starting from cha, ta, ta, ka, pa. Chai is starting from kha, pa, cha, tha, tha. After the second letters of the varga, the first letter is cha until kapai is chai. Okay. So that is the first letter of each varga is captured in the pratyahara chai. हकारस्य विषये प्रश्नाः सन्ति. हकारः अन्तस्थः वा ऊष्मवर्णः वा इति. हकारः ऊष्मवर्णः एव, न तु अन्तस्थः. मया वर्गे उक्तं यत् अन्तस्थवर्णानां केचन धर्माः हकारे अपि सन्ति. So sometimes it goes along with yavarala, but हकारः ऊष्मवर्णः एव. Okay. अतः ऊष्मवर्णेषु हकारस्य परिगणनम् अस्ति.
अन्तस्थवर्णेषु हकारस्य परिगणनं नास्ति। अन्तस्थाः इत्युक्ते यण् एव, यवर्ल। हल् प्रत्याहारे हकारः द्विवारं वक्तव्यः वा इति वक्तव्यः नास्ति। वयं यदा सूत्रक्रमेण पश्यामः तत्र द्विवारम् आगच्छति चेदपि हकारः एक एव। तत्र किमर्थं द्विवारम् उपदेशः इति चेत् इदानीं हश् इति वदामः चेत् तत्र हकारः इष्यते। पुनः अन्ते शल् इति वा झल् इति वदामः चेत् तत्रापि इष्यते। तदर्थं तत्र द्विवारं स्थापितं। हल् इति वदामः चेत् एकवारमेव। There are some questions which I am unable to understand. One second. Bhagini? Ha. ऊष्मवर्णान् विहाय अन्यानि व्यञ्जनानि यै. Can you please explain? I didn't understand. That's what I wrote in English. Yeah, what Ushma Varnas are sha, sha, sa, ha. So the pratyahara yai has all consonants other than sha, sha, sa, ha. Right. So you can go back and check. So yai has all letters other than sha, sha, sa, ha. Okay. Thank you. Yes. Thank you. Vasudevan Mahodaya, you have a question? Please unmute yourself if you want to ask. Pardon, in the between the course, in the course of a class, how can I raise a question unless I am unmuted? Please type in your questions. As we are seeing, like there are more than 100 live classes are attended by more than 300 people, right? So what we are doing is we are answering, everybody types in their questions and I am answering the questions and we are compiling it in an Excel sheet which is available from the course page. How cannot we be allowed to unmute ourselves and raise the question? You cannot unmute yourself. You can type in and ask your question. There's an option called question mark. There should be a question symbol on your phone or your computer. So you can type in your question through that. That can be done. Thank you. Shailaja Bhagini, what was your question? I did not. How many pratyahara are there for which there is also a similar sounding dhatu or pratyaya or something else? Because this, you know, yan. This is probably the only one. I can't, off the head, I can't think of anything else. So there won't be any confusion like that ever. Yeah, usually it's not. This is a very rare case. Yes. Okay. Yes, Shailaja PS Bhagini. What is your question about halo yamam yami lopaha? Namo namaha. Halo yamam yami lopaha. Iti andre halyam eva asti va pratyaharaha. हाँ, किम अस्ति? हल् अस्ति, यम् अस्ति. हाँ. Yamam
Yamam. Yamam is also the yam pratyahara. Shashti of yam is yamam. Okay. Yami lopaha. Okay, 2M. Yeah, there are two. I mean, the yam pratyahara is repeated twice in the sutra. Okay. We will come to classifications of varna. So Karkasha Vyanjana, Mridu Vyanjana, all as Bhagini said, we will be taking in the coming classes in Varna Vibhaga. Okay. So Halliti Pratyahara Dvayam Asti va Nasti. Halliti Eka eva Pratyaharaha. The Dvitiya Hal, that is, if you take only the 14th sutra, you cannot call it a pratyahara because it's a single letter. So having a single letter as a pratyahara doesn't make any sense. If Panini wants to say only hakara, he can just say hakara. He doesn't need to make a pratyahara. So hal is only from Hayavarat till the end. Okay. So I'll answer one last question. How do we identify pratyahara from a sutra? I think I showed last time. You have to, in the initial stages, you have to refer to a website or a book. So if you go to the ashtadhyayi.com website and search for the sutra, you will get the sutra in which words are separated. Based on that, you can understand which are the pratyaharas. Okay. So if there are other questions here, I will take a look and I will answer them in the sheet as we are running out of time. So Bhagini, samapayatu marhati. येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। नमस्कारः।